प्राण निलया प्राणपुत्राण जीवनः यज्ञकृतेभि यज्ञोपयज्ञसाधनः यज्ञान्तकृत्यज्ञकुर्या मन्नमन्नादयेव च आत्मयोनि स्वयं जातो वैकानासामदायनः देवकीनं धनस्रष्टा श्रीशरणायतः श्रीसर्वकारणायो ममेति वनमाली कलिताकी शक्ति शक्तिशनन्दकी श्रीमन्नारायणो विष्णुः विरक्षतु श्रीवासुदेवो विरक्षतु नमैति इति रव्येशयस्य केशवस्य महात्मनः नाम्नां सहस्रं दिव्यानां अशेषेण प्रकीर्तितं यैनं पुण्यस्य क्षत्रियो विजयी भवेत् वैश्योदनसंवृत्ताय सुधिसहस्रमानसः सहस्रं वासुदेवस्य नाम्नामेतत् प्रकीर्तयेत् यस्य विग्रहं याति स्वनाम सहस्रेण नित्यं भक्तिसमन्वितः वासुदेवस्य योगस्यो वासुदेवपरायणः सर्वपापविशुद्धात्मा याति ब्रह्मसनातनं न वासुदेव भट्टः अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां पुजस्वन्दं कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं रुक्मिणीकेलि संयुक्तं पीताम्बरसुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां पुजस्वन्दं कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्सानं वन्दे जगद्गुरुं कुटिलालक संयुक्तं पूर्णचन्द्रनिवारणं विलसत्कुण्डलधरं देवं कृष्णं वन्दे जगत्सुशोभितम् अवाप्ततुलसीगन्धं कृष्णं वन्दे जगद्गुरुं गोपिकानां कुजद्वन्द्वं कुङ्कुमाङ्कितवक्षसं श्रीनिकेतं महेश्वासं कृष्णं वन्दे जगद्गुरुं श्रीवत्सान्तं महोरस्वं वनमालाविराजितं शङ्खचक्रधरं देवं कृष्णं वन्दे जगद्गुरुं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं अलसी पुष्पसङ्काशं